नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीनस्तु ते नमस्ते गरुढारूढे कोलासुरभयङ्करे सर्वपापहरे लक्ष्मीनौ स्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीनौ स्तुते दे। सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायि मन्त्रमूर्ते सदा देवी महालक्ष्मी स्तुते आद्यन्तरिहि दे देवि दे। आद्यशक्तिमहेश्वरी योगजे योगसंभूते महालक्ष्मी नमो स्तुते महा महाशक्ति महोदरे महापापहरे देवि महालक्ष्मी नमो स्तुते पद्मासनस्तिदे परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते दे। जगत्स्थिते जगन्मात महालक्ष्मी नमो स्तुतिः ॐ श्रीमहालक्ष्मी नमः